परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। भागवतस्तदा गुणस्य भगवतः तदात्ममुक्तं न तु निर्गुणस्य तेन श्रुतौ अपि एवमेव अर्थः। ओम ईक्षतेर्नाशब्दम् ओम ब्रह्म शब्दवाच्यं न भवति इति पूर्वपक्षकाराणाम् आशयः। ब्रह्मणः वेद्यत्वमुक्तं तच्च यतो वाचो निवर्तन्ते इति श्रुतेः नाभिधया शब्दवृत्त्या भवितं युक्तम् इत्यादि रूपेण ब्रह्मणः अवाच्यत्वम् उक्तम्। अतः तदुत्तरत्वेन सिद्धान्त यत् सूत्रम् उच्यते ईक्षतेः नाशब्दम् ओम् इति। ईक्षतेः न अशब्दम् इति पदच्छेदः। अर्थात् ईक्षणीयत्वात् न अशब्दम् ब्रह्म अशब्दम् न अर्थात् अवाच्यं न भवति इति सूत्रार्थः। एवञ्च वेदवेद्यत्वं यत् अस्माभिः पूर्वस्मिन् सूत्रे प्रतिपादितं तत् समीचीनमेव इत्यर्थः। भाष्यम् एवं वर्तते। अशब्दम् इत्यस्य अर्थः कः? नास्ति शब्दः वाचकः यस्मिन् तदशब्दम् ईदृशं ब्रह्म न भवति किन्तु शब्दवाच्यमेव तत्। कुतः? ईक्षतेः इति तत्र उत्तरम् उक्तम्। अशब्दम् इत्यस्य विग्रहवाक्यम् एवं वर्तते। नास्ति शब्दः वाचकः यस्मिन् तत् अशब्दम्। यस्मिन् ब्रह्मणि वाचकशब्दः नास्ति इति यदुक्तम् अशब्दम् इत्यर्थः। अशब्दं न इति अत्र उच्यते। तदशब्दं अशब्दम् इत्यस्य विग्रहवाक्यं प्रदर्शितम्। शब्दः नास्ति शब्दः यस्मिन् तत् अशब्दम् अत्र न इति वर्तते। अतः अशब्दं ब्रह्म न इत्यर्थः। तदेव अत्र लिखितम् ईदृशं ब्रह्म न भवति। ईदृशम् इत्यस्य अशब्दं ब्रह्म न भवति। एवञ्च किं भवति इति प्रश्ने ब्रह्म तु शब्दवाच्यमेव तत्। शब्दवाच्यत्वं ब्रह्मणि वर्तते। तद्ब्रह्म च शब्दवाच्यं भवति। अतः अशब्दं न भवति इति। अत्र कारणं किम्? हेतुः कः उच्यते इति प्रश्ने ईक्षतेः इति उत्तरं दत्तम्। ईक्षतेः इत्यस्य ईक्षणीयत्वात् इत्यर्थः। अत्र एवं विचारः क्रियते। तन्तु औपनिषदं पुरुषं पृच्छामि इति बृहदारण्यकोपनिषदि उक्तम्। पूर्वमपि इदं वाक्यं प्रस्तुतमासीत्। तत्र एवं भवति औपनिषदं पुरुषं पृच्छामि इति उक्तम्। एवञ्च प्रष्टव्यः पुरुषः यः वर्तते तादृशपुरुषस्य औपनिषद् समाख्यादर्शनात् तत्र शब्दवाच्यत्वम् अङ्गीकरणीयम्। तत्र किम् उच्यते? अहम् अन्यत् यत्किञ्चित् पुरुषं नैव पृच्छामि, यङ्कमपि पुरुषं नैव पृच्छामि, तत्तु औपनिषदं पुरुषं पृच्छामि इति तत्र बृहदारण्यकोपनिषदि उक्तम्। एवञ्च औपनिषदम् इति कथनादेव उपनिषदैकसमधिगम्यत्वं पुरुषस्य उपलभ्यते। एवञ्च
उपनिषद्वेद्यत्वम् अस्माकं ज्ञायते। उपनिषद्वेद्यत्वम् अर्थात् शब्दवेद्यत्वम् अत्र ज्ञातम्। एवञ्च शब्दवाच्यत्वमेव भगवतः विष्णोः ब्रह्मणः वर्तते, न अशब्दत्वम् न अवाच्यत्वम्। अत्र इदमेव वाक्यम् अस्माकं प्रमाणं भवति। ईक्षतेः दृष्टत्वात् इति दर्शनात् इत्यर्थः अत्र लिखितम्। एवञ्च प्रष्टव्यस्य पुरुषस्य औपनिषत् समाख्या दर्शनात् इत्यर्थः। तत्तु औपनिषदं पुरुषं पृच्छामि इति वर्तते। जिज्ञास्यः यः पुरुषः वर्तते स तु उपनिषद्वेद्यः इति उक्तम्। एवञ्च अत्र ईक्षतेः इति एतदेव अस्यैव विवरणं तत्तु औपनिषदं पुरुषं पृच्छामि इति लिखितम्। अत्र ईक्षतेः इत्यस्य अर्थः कः? ईक्षति इति शब्दः वर्तते। ईक्षति शब्दस्य ईक्षणम् इत्यर्थः, दर्शनम् इत्यर्थः। ईक्षधातुः वर्तते। ईक्षधातोः भाववाचकतिप्रत्ययेन ज्ञातव्यम्। तिप्रत्ययः सर्वत्रापि कर्तृवाचको भवति, परन्तु भाववाचकत्वं तिप्रत्ययस्य कथम् अङ्गीकर्तुं शक्यते इति प्रश्ने तदुच्यते अयन्तु आर्षप्रयोगः। अत एव भावे तिप्रत्ययः अत्र इति अस्माभिरङ्गीकरणीयम्। अतः ईक्षतेः इत्यस्य ईक्षणीयत्वात् इत्यर्थः। अयमर्थः तस्मात् शब्दात् अस्माकम् उपलभ्यते। एवञ्च सर्वे वेदा यत्पदम् आमनन्ति इति कठोपनिषद्यपि उक्तम्। सर्वे वेदाः यत्पदम् आमनन्ति। एवञ्च सकलवेदवेद्यत्वम् उपनिषदि उक्तम्। ईक्षत्यत्वम् अस्माकं दृष्टम्। कुत्र दृष्टम्? श्रुतौ एव एतदुच्यते। सर्वे वेदा यत्पदम् आमनन्ति, अर्थात् यत्पदं यत्स्वरूपं ब्रह्मणः स्वरूपं विष्णोः भगवतः स्वरूपं सर्वे वेदाः आमनन्ति, अर्थात् सर्वे वेदाः भगवत्स्वरूपं प्रतिपादयन्ति। एवञ्च अनेन अस्माकं किं ज्ञायते? वेदवेद्यत्वं ज्ञातम्। अर्थात् शब्दवाच्यत्वं भगवति ब्रह्मणि वर्तते इति ज्ञातम्। अतः शब्दवाच्यत्वं नास्ति इति कथं वक्तुं शक्यते? अतएव अस्मिन् सूत्रे एवमुक्तम् ईक्षतेः दृष्टत्वात् ईक्षणीयत्वात्। सर्वत्र एतादृशप्रयोगाः अस्माकं श्रुतिषु लभ्यते। अतः भगवतः अवाच्यत्वं शब्द अवाच्यत्वं न वक्तव्यम्, किन्तु वाच्यत्वमेव अङ्गीकरणीयम्। तदेव भाष्येऽपि उक्तम्। सर्वे वेदा यत्पदम् आमनन्ति इत्यादि वाक्येभ्यश्च। एवञ्च अशब्दत्वं कथम्? पूर्वपक्षकारेण एतदुक्तमस्ति। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह अशब्दमस्पर्शमरूपमव्यम् तथारसं नित्यमगन्धवच्चयते अवचनेनैव प्रोवाच यद्वाचा अनभ्युदितम् येन वागभ्युज्यते यच्छ्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतम् इत्यादि वचनानि तत्र पूर्वपक्षकारेण उदाहृतानि सन्ति। यतो वाचो निवर्तन्ते इति वाक्यस्य वेदवाक्यस्य शब्द अवाच्यत्वम् इत्यर्थः।
तत्रैव उक्तं किल अप्राप्य मनसा सह मनसः गोचरत्वमपि ब्रह्मणः नास्ति अर्थात् वाचाम् अगोचरः सः शब्दवाच्यो न मनसापि प्राप्यो न भवति इत्यादिकं तत्र उक्तम्। एवञ्च तत्र अवाच्यत्वं वेदेष्वेव अवाच्यत्वम् उक्तम्। शब्दवाच्यत्वं भवद्भिः कथं समर्थितम्? तन्तु औपनिषदं पुरुषं पृच्छामि इति वाक्येन अपि च सर्वे वेदा यत्पदम् आमनन्ति इति वाक्येन स्मृतिवाक्येन च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् इति लिखितम् अस्ति। एवञ्च एतादृशश्रुतिस्मृतिवाक्यैः शब्दवाच्यत्वं भवद्भिः समर्थ्यते। एवमेव मयापि यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति काचन श्रुतिरेव वर्तते। पुनः एतादृशानि बहूनि वाक्यानि उपलभ्यन्ते येन वाग्विद्युते यत् श्रोत्रेण शृणोति येन श्रोत्रमिदं श्रुतं यतो वाचो निवर्तन्ते। एवमेव बहूनि वाक्यानि उपलभ्यन्ते तत्सर्वम् उक्तं यद्वाचा अनभ्युदितम् इति लिखितं। वाचा अनभ्युदितम् वचनवेद्यत्वं नास्ति इति सुस्पष्टं लिखितं वर्तते। अपि च भागवतेऽपि मैत्रेयवाक्यं वर्तते यतो अप्राप्य निवर्तन्ते वाचश्च मनसा सह अहञ्च अन्य इमे देवा तस्मै भगवते नमः इत्यादीनि वाक्यानि उपलभ्यन्ते। अतः अवाच्यत्वम् इति पूर्वपक्षकारः एवं वदति इति मयापि वेदवाक्यम् उद्धृत्य वेदवाक्य उदाहरणपुरस्सरमेव अवाच्यत्वं मया प्रतिपादितम्। भवद्भिः किमुच्यते? सर्वे वेदा यत्पदम् आमनन्ति तन्तु औपनिषदं पुरुषं पृच्छामि इत्यादि वेदवाक्यानि उद्धृत्य भवद्भिः शब्दवाच्यत्वम् उच्यते। भवतु नाम शब्दवाच्यत्वं वेदैश्च सर्वैरहमेव वेद्यः इत्यादि वेदनात् वेद इत्याहुः इत्यादि व्युत्पत्त्या च भगवतः शब्दवाच्यत्वं यद्यङ्गीक्रियते तर्हि यतो वाचो निवर्तन्ते इत्यस्य वाक्यस्य का गतिः? अस्य वाक्यस्य कः अर्थः इति यदि प्रश्नः क्रियते तर्हि इदमुत्तरम् इति सिद्धान्तिनाम् आशयः। ते किं वदन्ति तदेव अशब्दन्तु कास्तेन अशब्दितत्वात् इत्यर्थः। अर्थात् अशब्दत्वं कुतः उक्तं ब्रह्मणः इति चेत् साकल्येन अवक्तृत्वम् अवाच्यत्वम्। ईक्षणीयत्वतो विष्णोः शब्द अवाच्यत्वं न सिद्ध्यति। एवञ्च अवाच्यत्वं कथं? तस्य समन्वयः कथम् इति चेत् अवाच्यत्वं पुनः साकल्येन अवक्तृत्वम् अवाच्यत्वम्। अर्थात् भगवति ये गुणाः सन्ति ते तान् सर्वान् अपि गुणान् शब्दैः वर्णयितुं न शक्यते। अतः भगवत्स्वरूपं यद्वर्तते, भगवत्स्वरूपं कथं वर्तते? सत्यं ज्ञानमनन्तं ब्रह्मा इति उक्तम्। सर्वत्र व्याप्तवान् भगवान् विष्णुः। एवञ्च भगवतः यत् स्वरूपं निगूढं रहस्यं वर्तते, एवञ्च तस्य स्वरूपं कथं वा शब्देन वक्तुं शक्यते? सत्यं ज्ञानमनन्तं ब्रह्मा यतो तत्र इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिदं विधन्ति इति तस्य शब्दवाच्यत्वं युज्यते एव।
सत्यं ज्ञानमनन्तं ब्रह्म इति उक्तं किल। सत्यस्वरूपः ज्ञानस्वरूपः अनन्तस्वरूपः इति तत्र अनन्तत्वादि धर्माः सन्ति इत्यपि प्रतिपादितम्। एवञ्च किञ्चिद्रूपेण शब्दवाच्यत्वं वर्तते। साकल्येन ब्रह्मणः शब्दवाच्यत्वं न भवति। यतः ब्रह्मणः स्वरूपं पूर्णरूपेण अस्माभिः न ज्ञातं वर्तते। यदि ज्ञातं स्यात् तर्हि एव शब्देन वक्तुं शक्यते, शब्देन वक्तुं पारयामः वयम्। यदि वस्तुनः पूर्णरूपेण स्वरूपमेव न ज्ञातं, येन केनापि न ज्ञातं, ब्रह्मणापि विष्णोर्नुकं वीर्याणि कप्रयोजन् यः पार्थिवानि विममे रजांसि इति श्रुतिरपि वदति। विष्णोर्नुकं वीर्याणि कः प्रवोचम् यः पार्थिवानि विममे रजांसि। पृथिव्यां यानि रजांसि वर्तन्ते तेषां रजसां गणनाम् अपि कर्तुं शक्तो भवति कदाचित् चतुर्मुखब्रह्मा। परन्तु विष्णोर्नुकं वीर्याणि कः प्रवोचन्। भगवतः यत् स्वरूपं वर्तते तेषां गुणानां साकल्येन को वा वक्तुं समर्थो भवति। तदेव गतकक्षायामपि मया उदाहृतं। नरमापि पदाङ्गुलीलसन्नखदूराजदनन्तसद्गुणान् गणयेद्गणयञ्चनारतं परमान् कोऽस्य परो गुणान् वदेत्। भगवतः वक्षसि स्थानं प्राप्य तत्रैव स्थितवती इयं रमा, इयं लक्ष्मीः। सापि भगवतः गुणान् पूर्णरूपेण नैव जानाति। नरमापि पदाङ्गुलीलसन्नखदूराजदनन्तसद्गुणान् भगवतः पादाङ्गुष्टनखस्य स्पर्शनं यद्रजः तत्र नखस्य संयोगः यस्मिन् रजसि वर्तते तद्गतगुणानां गणने प्रयत्नं कृतवती इयं रमा। अद्यापि तत्र साफल्यं न प्राप्ता। एवञ्चेत् भगवतः सम्पूर्णस्वरूपं को वा शब्देन वक्तुं शक्यते इति दृष्ट्या साकल्येन अवक्तृत्वम् अवाच्यत्वम्। साकल्येन अज्ञातत्वं मनसापि अज्ञातम् इति उच्यते। अप्राप्य मनसा सह इत्युच्यते। अतः अशब्दन्तु कार्त्स्नेन अशब्दितत्वात् इति भाष्ये उक्तम्। यत्र कुत्रापि एवं वक्तुं शक्यते वा, एवं वर्तते वा लोके इति चेत् वर्तते। पश्यन्तोऽपि न पश्यन्ति मेरोरूपं विपश्चितः इति अस्माकं श्रूयते। पश्यन्तोऽपि न पश्यन्ति मेरोरूपं विपश्चितः। विपश्चितः ज्ञानिनः मेरोः रूपं पश्यन्ति वा न वा पश्यन्ति। परन्तु पश्यन्तोऽपि न पश्यन्ति न पश्यन्ति च। यं पश्यन्ति न पश्यन्ति इति विरुद्धं किल? नैव विरुद्धम्। किञ्चित् रूपेण पश्यन्ति, पूर्णरूपेण मेरोः स्वरूपं न पश्यन्ति इत्यर्थः। एवञ्च मेरोः ज्ञानिनः मेरुपर्वतस्य सुवर्णमयस्य मेरुपर्वतस्य स्वरूपमेव पूर्णरूपेण न ज्ञातवन्तः इत्युच्यते। एवञ्च अयं दृष्टान्तः एतस्मिन् अर्थे किञ्चित् ज्ञायते किञ्चित् न ज्ञायते, पूर्णरूपेण न ज्ञायते इत्यस्मिन् अर्थे इदमुदाहरणं दत्तम्। एवञ्च
भगवतः ज्ञानं वर्तते वा न वा, शब्देन प्रतिपादयितुं शक्यते वा न वा, प्रतिपादयितुं शक्यते। भगवान् सर्वोत्तमः वर्तते, अनन्त अनवद्य परिपूर्णः इत्यादि दोषविदूरः इति शब्देन भगवान् उक्तः एव। परन्तु भगवत्स्वरूपं यदस्ति तत् पूर्णरूपेण येन केनापि ज्ञातुं न शक्यते। अतः ज्ञातुमेव यदि न शक्यते तर्हि कथं वा वक्तुं शक्यते। अतः शब्द अवाच्यत्वं तादृश अर्थं स्वीकृत्य शब्दवाच्यत्वम् उक्तम् इति अत्र उच्यते। दृष्टोऽपि मेरोः कार्त्स्नेन अदर्शनात् अदृष्टः कथ्यते। अन्यथा यत इति अन्यथा एतदन्यथा यत इति अप्राप्य इति अनभ्युदितमिति तदेव ब्रह्म इति च व्याकुप्येत तदेव उच्यते। एवमेव अर्थः करणीयः। कथम् अर्थः करणीयः? कार्त्स्नेन अवक्तृत्वाद् अवाच्यत्वम् इत्येव कथनीयम्। एतदन्यथा एवं यदि नाङ्गीक्रियते, कार्त्स्नेन रूपेण अवक्तृत्वम् इत्येव अङ्गीकरणीयम्। सम्पूर्णरूपेण भगवतः शब्दवाच्यत्वमेव न इति यद्यङ्गीक्रियते तर्हि यतो वा इमानि भूतानि जायन्ते प्राप्य मनसा सह यद्वाचा अनभ्युदितं येन वागभ्युद्यते तदेव ब्रह्म इत्यादीनि यानि वाक्यानि सन्ति तेषां वाक्यानाम् अर्थकथनं दुःशकं भवति। तदेव ब्रह्म इत्यपि उच्यते। तत्र तदेव ब्रह्म इति तत्शब्देन ब्रह्मशब्देन च वाच्यत्वं तत्र उपलभ्यते किल। अतः येन केनापि शब्देन अवाच्यत्वम् इति कथं वा वक्तुं शक्यते। अतः तदेव ब्रह्म इति च व्याकुप्येत। स्वात्मना वेदेन ज्ञापनं खलु स्वप्रकाशतया न विरुध्यते। पूर्वपक्षिभिः अन्या च आशंका अत्र उपस्थापिता पूर्वम्। केयमाशंका? तैरुक्तम् यदि शब्दवाच्यत्वम् अतः अङ्गीक्रियते तच्च शब्दवेद्यत्वम्। एवं चेत् भगवतः स्वप्रकाशत्वहानिः। भगवान् स्वप्रकाशः इत्युच्यते। भगवती परप्रकाश्यत्वं नास्ति, स्वप्रकाशत्वम् अङ्गीकृतम्। परप्रकाश्यत्वं यदि नाङ्गीक्रियते तर्हि वेदवेद्यत्वं कथम् इति शब्दवाच्यत्वं यद्यङ्गीक्रियते तर्हि भगवतः स्वप्रकाशत्वस्य हानिर्भवति इति च आशंका तत्र उपस्थापिता। तदेव उच्यते स्वात्मना वेदेन ज्ञापनं खलु स्वप्रकाशतया न विरुध्यते। तदेव उच्यते। एवञ्च वेदवेद्यत्वं यद्यङ्गीक्रियते तर्हि तत्र स्वप्रकाशत्वं न वक्तव्यम् इति नास्ति। स्वप्रकाशत्वं नाम भगवतः स्वप्रकाशत्वं वर्तते, परन्तु भगवतैव कथितानि भगवतैव उक्तोऽयं वेदः, अर्थात् वेदाः एव एनं वेदयन्ति। ते च वेदाः प्रलयकालेऽपि भगवतः बुद्धौ स्थिताः। तदेव उच्यते वेदा नित्या समस्ताश्च शाश्वताः विष्णुबुद्धिगाः सर्गे सर्गे अमुनैव प्रकाश्यन्ते तमस्ततः महात्मनः इति वर्तते। नित्यया नित्यास्तोमि ब्रह्म तत्परमं पदं वाचा विरूप नित्यया इत्यादीनि वाक्यानि वेदे एव उपलभ्यन्ते अस्माकम्। तत्र उच्यते वेदा नित्या समस्ताश्च शाश्वताः विष्णुबुद्धिगाः
प्रलयकाले वेदाः कुत्र गताः इति चेत् शाश्वताः विष्णुबुद्धिगाः विष्णुबुद्धौ स्थिताः अनन्तरं तस्मादेव बहिर्निर्गताः तत्र आनुपूर्व्याम् अपि व्यत्यासः न भवति पुरुषैः नैव निर्मितोऽयं वेदः अतः वेदस्य अपौरुषेयत्वम् भगवता कथितत्वं वर्तते किल इति चेत् भगवता निर्मितत्वं वेदस्य नास्ति पूर्वकल्पे ये वेदाः विष्णुबुद्धिगाः तान् एव वेदान् पुनः उज्जहार हरिः चतुर्मुखब्रह्माणम् उद्दिश्य तावदेव अतः भगवत्कर्तृत्वमपि वेदस्य नाङ्गीक्रियते भगवत्कर्तृत्वं नाम किम् इति चेत् भगवद्बुद्धौ विष्णोः बुद्धौ ये वेदाः पूर्वं प्रलयकालेऽपि स्थिताः शाश्वताः विष्णुबुद्धिगाः समस्ताश्च नित्याः तेषाम् एव नित्यानां तेषां बुद्धौ स्थितानां बहिः पुनः उद्गिरणम् एव अतः वेदानां नित्यत्वं वर्तते एवञ्च वेदेन भगवतः ज्ञापनं यदि उच्यते तर्हि स्वप्रकाशत्वस्य हानिर्न भवति भगवत्स्वरूपत्वमेव वर्तते किल अर्थात् भगवद्बुद्धौ स्थिताः अपौरुषेयाः तस्य स्वात्मकत्वं तु उपरि वक्ष्यते एवञ्च भगवत्स्वरूपत्वं वेदस्य इति अत्र वाक्यं प्रयुक्तम् स्वात्मना वेदेन ज्ञापनं खलु स्वप्रकारतया न विरुध्यते इति लिखितम् वेदस्य स्वात्मकत्वं कथम् वेदस्य ब्रह्मरूपत्वं कथम् इति प्रश्ने उपरि वक्ष्यते उत्तरत्र तस्य व्याख्यानं क्रियते उत्तरत्र तस्य उत्तरमपि दीयते उत्तराधिकरण पुनः उत्तरत्र अधिकरणानि बहूनि सन्ति तत्र अस्य प्रश्नस्य उत्तरम् अस्माभिः उच्यते इति अत्र लिखितम् अतः यतः वेदानां जडत्वात् भगवतः ब्रह्मणः चेतनत्वात् चेतनस्य ब्रह्मणः जडरूपस्य वेदस्य च स्वात्मकत्वं कथम् इति प्रश्नः तत्र उत्पद्यते एव अतः तस्य उत्तरम् उपरि वक्ष्यते इति लिखितम् उपरि कुत्र वक्ष्यते उपरि पुनः ओम् उत्तरत्र सूत्राणि बहूनि सन्ति बहुषु सूत्रेषु एतादृशस्य प्रश्नस्य उत्तरम् अस्माकम् उपलभ्यते कुत्र तद्धर्माद्यधिकरणम् इति वर्तते तद्धर्माधिकरणे एतस्य प्रश्नस्य उत्तरं लिखितं वर्तते इति उच्यते अतः भगवतः शब्द अवाच्यत्वं नाङ्गीकरणीयम् ईक्षतेः दृष्टत्वात् ईक्षतेः इति अत्र उत्तरं दत्तम् टीकायां तस्मात् शब्दवाच्यं ब्रह्म इति लिखितम् टीकायाम् एतदुच्यते ईक्षतेः इति भावेति प्रत्ययस्तु आर्षः भावेति प्रत्ययः ईक्षणम् इत्यर्थः एवञ्च भावार्थः ईक्षतेः इत्यस्य ईक्षति इति वर्तते तत्र कर्ता श्रूयते ईक्षते इति धातुवाचक ईक्षति शब्दः लक्षणया धात्वर्थ ईक्षणपरः लक्षणया धात्वर्थः कः ईक्षणम् इत्यर्थः ईक्षणपरः ईक्षितृत्वशमनात् इत्यन्ये अन्ये पुनः किं वदन्ति तदैक्षत बहुस्यां प्रजायेयेति इति ईक्षणीयत्वस्य श्रवणात् ईक्षितृत्वं श्रुतं वर्तते तदैक्षत इत्यादिषु इति व्याख्यानमपि कृतम् ईक्षणपरः इत्यपि वक्तुं शक्यते एवञ्च आर्षप्रयोगः भावेति प्रत्ययः इति अस्माभिः ज्ञातव्यम् अन्यथा यथ इति अर्थात् एवमुच्यते इदम्
देवदत्तः कस्याः निवृत्तः इत्युक्ते काशीं स्पृष्ट्यैव निवृत्तः इत्यधिगम्यते। एवं यतो वाचो निवर्तन्ते इत्युक्ते कथञ्चित् गोचरं कृत्वैव निवर्तन्ते इत्यधिगम्यते। एतदुच्यते इदानीं यतो वाचो निवर्तन्ते इत्यस्य वाक्यस्य पूर्णरूपेण कः अर्थः भवति? वाचः निवर्तन्ते अर्थात् किञ्चित् पर्यन्तं गत्वा तत्र स्पृष्ट्वा अनन्तरं निवर्तन्ते इत्यर्थः। इदानीम् अत्र वाक्यप्रयोगः एवं भवति। काशीं गतः देवदत्तः तस्मात् निवृत्तः इति वर्तते। देवदत्तः कस्मात् निवृत्तः? काशीप्रदेशात् निवृत्तः। एवञ्च काशीप्रदेशं स्पृष्टवान् वा न वा? स्पृष्टवान्। तस्मात् निवृत्तः। एवमेव वेदाः किञ्चित् रूपेण स्वसामर्थ्यानुगुण्येन भगवतः स्वरूपं कथयन्ति न कथयन्ति इति न। अतः शब्दवाच्यत्वं वर्तते, परन्तु निवर्तन्ते, स्पृष्ट्वा निवर्तन्ते अर्थात् पूर्णरूपेण भगवत्स्वरूपं प्रतिपादयितुं वेदाः न शक्ताः। कथिनं लिखितं देवदत्तः कस्याः निवृत्तः इत्युक्ते काशीं स्पृष्ट्वैव निवृत्तः इत्यधिगम्यते। यथा एवं यतो वाचो निवर्तन्ते इत्युक्तेः कथञ्चित् गोचरं कृत्वैव सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि शब्दैः कथञ्चित् अर्थात् किञ्चित् रूपेण भगवतः वाच्यत्वं विधाय पूर्णरूपेण वाच्यत्वं कर्तुं दुःशकमिति भावेन वाचः निवर्तन्ते। एवञ्च साकल्येन अवक्तृत्वम् अवाच्यत्वम् इत्यर्थः। एवम् अप्राप्य मनसः सः इत्यत्रापि अप्राप्य इत्यत्र प्रकर्षेण न प्राप्तिः कथञ्चित् लब्ध्वा इत्यर्थ प्रतीयते। एवञ्च कथञ्चित् मनसापि सः विषयो भवति, मनसः विषयो न भवति इति नार्थः। यदि मनसः भगवान् विषयो न भवति तर्हि भगवतः ध्यानं कथं कर्तुं शक्यते भोः? सर्वत्रापि इदानीं कृष्णमन्त्रस्य उपदेशः भवति, नरसिंहमन्त्रस्य उपदेशः भवति, धन्वन्तरिमन्त्रस्य, एवं भगवतः नानारूपाणि यानि सन्ति तेषां रूपाणां ध्यानप्रसङ्गे मनसा भगवान् उपलभ्यते वा न वा? लभ्यते, परन्तु पूर्णरूपेण न उपलभ्यते। यतः धन्वन्तरिरूपेण वा वासुदेवरूपेण वा अन्यद्रूपेण वा भगवतः ध्यानं कर्तुं शक्यते। भगवतः स्पर्शनमपि मनसा स्पर्शनमपि कथञ्चित् स्यात्, परन्तु भगवतः कति रूपाणि सन्ति? अनन्तानि रूपाणि सन्ति। एवञ्च तज्ज्ञानमस्माकं वर्तते वा? नैव। अतः अनन्तरूपत्वादेव अर्जुनः एवमेव उवाच कृष्णं प्रति। स्वयमेव श्रीकृष्णः अर्जुनस्य दिव्यदर्शनं दत्तवान्। विश्वदर्शनं यदा प्रदर्शितवान् सः अर्जुनः दिव्यदृष्टिं स्वीकृत्य पश्यति। अनन्तबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूप इति वर्तते। अनन्तबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूप इत्येव उक्तवान्। अनन्तबाहवः, अनन्त उदराणि, अनन्तशीर्षाणि, एवं रूपेण अनन्तत्वं भगवतः वर्तते चेत् तस्य सम्पूर्णरूपेण कथं वा शब्देन बोधयितुं शक्यते? किञ्चित् रूपेण वक्तुं शक्यते एव। अतः साकल्येन अवाच्य इत्येव अङ्गीकरणीयम्। तदेव अत्र लिखितम्।
यतो कृत्वे निवर्तन्ते एवम् अप्याप्य इत्यत्रापि प्रकर्षेणेन कथञ्चिल्लब्ध्वा इत्यर्थः प्रतीयते। अनभ्युदितम् अभितो नोदितम् कियद् कियत् उदितमेव इत्यर्थः। अनभ्युदितम् इत्यस्य अभितः नोदितम् पूर्णरूपेण भगवतः उक्तिः न भवति, किन्तु कियद् उदितमेव, कियत् इति न अत्र त्रुटिः वर्तते, किञ्चित् उदितमेव भगवतः किञ्चित् स्वरूपं वेदेषु उदितमेव वर्तते। अन्यथा वेदानां व्यर्थता स्यात्। अन्यथा वेदाः किं कुर्वन्ति भगवत्स्वरूपकथनं विना। अतः वेदैश्च सर्वैरहमेव वेद्यः इति वदति किल कृष्णः साक्षात्। मत्स्वरूपमेव उपवर्णयन्ति वेदाः इति। एवञ्च वेदवेद्यत्वं सुस्पष्टम्, एवञ्च किञ्चित् उदितमेव इत्यर्थः। तस्मात् तत्र कार्स्तेन अगोचरत्वमेव इति साधु व्याख्यातम्। समीचीनतया अस्माभिः तथा व्याख्यानं कृतं वर्तते। कार्स्तेन नाजोऽपि अभिधातुमीश इति स्मृतेश्च। स्मृतिरपि इयम् एवं सुस्पष्टं वदति, कार्स्तेन न अजोऽपि अभिधातुमीशे। तदेव उच्यते। कार्स्तेन अर्थात् पूर्णरूपेण ब्रह्मणः सर्वांशरूपेण वक्तुं न पार्यते इति स्मृतिः सुस्पष्टम् उच्यते। अतः तस्य वेदस्य अतः तत्र एवमेव व्याख्यानं करणीयम्। तस्य स्वात्मकत्वं तु उपरि वक्ष्यते इति भाष्ये उक्तम्। अत्र टीकायां तस्य व्याख्यानं क्रियते। तस्य वेदस्य उपरि वक्ष्यते इति उक्तम्। उपरि इत्यस्य उत्तरत्र अधिकरणे बहुषु अधिकरणेषु अयमर्थो आगच्छति। तत्र तद्धर्माद्यधिकरणेषु इत्येवं ध्येयम् इति लिखितम्। अतः तद्धर्माधिकरणम् इति वर्तते। अनन्तरम् अन्यदपि अधिकरणं वर्तते। तत्रापि साकल्येन अवक्तृत्वम् अवाच्यत्वम् इत्यादिकं कथम्, अपि च वेदस्य ब्रह्मस्वरूपत्वम् इति अत्र उक्तं तत् कथं सम्भवति इत्यादिकम् उत्तरत्र उच्यते इति टीकायां स्पष्टीकृतम्। पुनः भाष्ये एतदस्ति। स्यादेतत् वाच्यत्वेन ईक्षितः पुरुषः सगुणोऽस्तु तत्तद्गृहीतशक्तयः वेदाः शुद्धे पूर्णे वाच्यलक्षणया पर्यवस्येयुः इति चेत् तत्र तदेव उच्यते। स्यादेतत् भवतु नाम भवद्भिः यदि वक्ष्यमाणं मद्वाक्यं नोपपद्यते तर्हि त्वया यदुक्तं तत् स्यात्, तदेव उच्यते स्यादेतत् इति। वक्ष्यमाणं मद्वाक्यं न उपपद्यते, मया यद् वाक्यम् उच्यते तस्य वाक्यस्य तद्वाक्यं संगतं यदि न भवति इति भवतां ज्ञानं भवति तर्हि त्वया यदुक्तं तत् स्यात् इति पूर्वपक्षिणाम् अयम् अभिप्रायः। परन्तु सः वदति वाच्यत्वेन ईक्षितपुरुषः वर्तते, शब्दवाच्योऽपि ब्रह्म भवितुमर्हति इति पूर्वपक्षकारः एवं वदति। परन्तु अस्माकं मते ब्रह्मद्वयं वर्तते, निर्गुणं ब्रह्म सगुणं ब्रह्म इति। एवञ्च सगुणं ब्रह्म विष्णुः कृष्णः इत्यादि नामानि यानि श्रूयन्ते भवद्भिः गृहीतानि यानि रूपाणि वर्तन्ते तानि सर्वाण्यपि रूपाणि सगुणब्रह्म शब्देन कथ्यन्ते। अतः वाच्यत्वं नास्ति इति न ब्रूमः। सगुणब्रह्मणः वेद अहमेव वेदैश्च सर्वैरहमेव वेद्यः इत्यस्य कृष्णः वदति। कृष्णः कीदृशः, कृष्णस्य स्वरूपं किम् इति चेत् कृष्णः सगुणं ब्रह्म। निर्गुणं ब्रह्म इति अन्यद्वर्तते। निर्गुणब्रह्मणः पुनः शब्दवाच्यत्वं नास्ति।
ಯಥೋ ವಾಚೋ ನಿವರ್ತಂತೆ ಅಪ್ರಾಪ್ಯ ಮನಸಾ ಸಹ ಇತಿ ನಿರ್ಗುಣ ಬ್ರಹ್ಮಾಣಂ ಉದ್ದೇಶ್ಯ ಏತತ್ ಸರ್ವಂ ಉಕ್ತಂ. ಶಬ್ದವಾಚ್ಯತ್ವಂ ಪುನಃ ಉಚ್ಯತೆ ಕಿಲ ವೇದೈಶ್ಚ ಸರ್ವೈರಹಂ ವೇದ್ಯಃ ಇತ್ಯಾದೀನಿ ಸಂತಿ ಕಿಲ. ಶಬ್ದವಾಚ್ಯತ್ವಂ ಸಗುಣ ಬ್ರಹ್ಮಣಃ ಕೃಷ್ಣಸ್ಯ ರಾಮಸ್ಯ ವಿಷ್ಣೋಃ ವಾ ಭವೇದೇವ ತದೇ ಉಚ್ಯತೆ. ವಾಚ್ಯತ್ವೇನ ಈಕ್ಷಿತ ಪುರುಷಃ ಸಗುಣೋऽಸ್ತು ತತ್ರ ಗೃಹೀತಶಕ್ತಯಃ ವೇದಾಃ ತತ್ರ ಅಭಿಧಾವೃತ್ಯ ಸಗುಣಬ್ರಹ್ಮಾಣಂ ಉದ್ದೇಶ್ಯ ವೇದಾಃ ವದಂತಿ ತತ್ಸ್ವರೂಪಂ ವದಂತಿ ವೇದವೇದ್ಯತ್ವಂ ಅಂಗೀಕೃತಂ. ಶುದ್ಧೇ ಪೂರ್ಣೇ ವಾಚ್ಯಲಕ್ಷಣಯಾ ಪರಿವಸ್ಯೇಯುಃ ಲಕ್ಷಣಯಾ ಪುನಃ ಲಕ್ಷಣಾವೃತ್ತಿಂ ಆಶ್ರಿತ್ಯ ಶಬ್ದವಾಚ್ಯತ್ವಂ ನಿರ್ಗುಣ ಬ್ರಹ್ಮ ಇತಿ ಯದ್ವರ್ತತೆ ತಸ್ಮಿನ್ ಬ್ರಹ್ಮಣಿ ಶಬ್ದವಾಚ್ಯತ್ವಂ ನ ಭವತಿ. ಯತಃ ನಿರ್ಗುಣತ್ವಾದೇವ ನಿರ್ಗುಣಃ ನಿರ್ಧರ್ಮಕಃ ನಿರಾಕಾರಃ ನಿರೂಪಃ ಇತ್ಯುಚ್ಯತೆ. ಅತಃ ಶಬ್ದವಾಚ್ಯತ್ವಾಕ್ಯಧರ್ಮೋಪಿ ತತ್ರ ನಾಸ್ತಿ ಗುಣಾಃ ಅಪಿ ನ ಸಂತಿ ಸಹ ನಿರ್ಗುಣಂ ಬ್ರಹ್ಮ ಇತ್ಯುಚ್ಯತೆ. ಅತಃ ಶುದ್ಧಂ ಬ್ರಹ್ಮ ಇತ್ಯೇವ ಉಚ್ಯತೆ. ತತ್ರ ಶಬ್ದವಾಚ್ಯತ್ವಂ ಬಾಧಿತಂ ಭವತಿ. ಅತಃ ಲಕ್ಷಣಾವೃತ್ತಿಂ ಸ್ವೀಕೃತ್ಯ ವೇದವಾಕ್ಯಾನಾಂ ಅರ್ಥಬೋಧಕತ್ವಂ ಅಂಗೀಕ್ರಿಯತೆ. ನ ಪುನಃ ಸಾಕ್ಷಾತ್ ಶಬ್ದವಾಚ್ಯತ್ವಂ ನಿರ್ಗುಣ ಬ್ರಹ್ಮಣಃ ನಾಸ್ತಿ ಇತಿ ಅತ್ರ ಪೂರ್ವಪಕ್ಷಿಣಾಂ ಆಶಯೋ ವರ್ತತೆ. ತದೇವ ಅತ್ರ ಲಿಖಿತಂ. ಅಸ್ಯ ಉತ್ತರತ್ವೇನ ಇದಾನಿಂ ಟೀಕಾಯಾಂ ತದೇವ ಲಿಖಿತಂ ಸ್ಯಾದೇತದಿತಿ. यदि वक्ष्यमाणं मद्वाक्यं नोपपद्यते तर्हि त्वया यदुक्तं तत् स्यात्. स्यादेतत् तदेव उच्यते. वक्ष्यमाणं मद्वाक्यं यदि नोपपद्यते तर्हि त्वया यदुक्तं निर्गुणं ब्रह्म वर्तते सगुणं ब्रह्म वर्तते इत्यादिकं यद् उच्यते तत्सर्वम् अहमपि अङ्गीकरोमि इति आशयः अत्र विद्येत् इत्यर्थः. वक्ष्यमाणम् आह वाच्यत्वेन इत्यादि तदेव लिखितं. वाच्यत्वेन ईक्षितः पुरुषः वक्ष्यमाणं नाम एतदेव उत्तरत्र वक्तुम् इच्छति. अतः अत्र उत्तरं किम् इति चेत् गौणश्चेन्नात्मशब्दात् भूम् एवञ्च वेदैश्च सर्वैरहमेव वेद्यः इत्यादीनि यानि वाक्यानि सन्ति वेदेष्वेव एतादृशवाक्यानि यत्र उपलभ्यन्ते तेषां समेषां वाक्यानां सगुणपरत्वं सगुणब्रह्मणि ये गुणाः सन्ति तान् गुणान् वर्णयन्ति वेदाः. अतः गौणब्रह्मणः शब्दवाच्यत्वम् अङ्गीक्रियते निर्गुणब्रह्मणः शब्दवाच्यत्वं नास्ति. अतः मया निर्गुणब्रह्मणः जिज्ञासा इति अङ्गीकृता तस्यैव लक्षणं न वक्तुं शक्यते. अतः सगुणब्रह्मणः लक्षणम् उक्त्वा सगुणब्रह्मणः यदा ज्ञानं जायते अनन्तरं तद्वारा निर्गुणब्रह्मणः ज्ञानमस्माकं जायते इति तेषां वादः. वादसरणिरेवं वर्तते. अतः गौण अर्थात् सगुणब्रह्म शब्दवाच्यं सगुणब्रह्म शब्दवाच्यं भवितुमर्हति इति चेत् गौणश्चेत् गौणः पुरुषः शब्दवाच्यः इति यद्युच्यते भवद्भिः उच्यते तर्हि न आत्मशब्दात् आत्मशब्दप्रयोगः वर्तते. एवञ्च आत्मा इति शब्दप्रयोगः किं वदति इति चेत् तत्पुनः विष्णुरेव निर्गुणब्रह्म सगुणब्रह्म इति ब्रह्मणि द्वैविध्यं नाङ्गीक्रियते. मत्तः परतरं नास्ति किञ्चिदस्ति धनञ्जय इति स्पष्टं श्रीकृष्णः गीतायाम् उक्तम्. मत्तः परतरं किञ्चित् नान्यदस्ति धनञ्जय. अहमेव सर्वोत्कृष्टः सर्वोत्तमः सकल जगदुत्पत्तिस्थितिलयकर्ता अहमेव
इति स्पष्टं वारं वारं बहुत्र बहुपुराणेषु वेदेषु उपनिषत्सु च एवं सुस्पष्टमुक्तवान् वर्तते। अतः सः सगुणब्रह्मणः एव सकलशब्दवाच्यत्वम् अङ्गीक्रियते, न पुनः तत्र सगुणब्रह्मणः शब्दवाच्यत्वं निर्गुणब्रह्मणः तत्र जिज्ञासा इत्यादिकं न उपयुज्यते, न समर्थयितुमपि शक्यते। तदेव उच्यते गौणश्चेत् न आत्मशब्दात् इति लिखितम्। आत्मशब्दः श्रूयते, अतः श्रुतिषु पुनः निर्गुणपुरुषस्यैव आत्मशब्देन अभिधानं वक्तुं शक्यते। अतः पूर्णब्रह्म इति यद्वर्तते तत् शब्दवाच्यमेव भवति, लाक्षणिकं न भवति। किन्तु अभिधावृत्त्यैव निर्गुणब्रह्म इति यदुच्यते तत्रापि गुणाः सन्ति, आकारो वर्तते इति दृष्ट्या तत्र शब्दवाच्यत्वम् अङ्गीकृतं वर्तते। अतः ओम ईक्षतेः नाशब्दम् ओम ईक्षणीयत्वात् ब्रह्म शब्द अवाच्यं भवितुं नार्हति। गौणः पुरुषः शब्दवाच्यो भवति वा? नैव भवति। अपि च गौणपुरुषस्य केवलं शब्दवाच्यत्वं, निर्गुणस्य शब्दवाच्यत्वं नास्ति इति भेदं स्वीकृत्य यत् समर्थ्यते तदसमीचीनम् इति इत्यस्मिन् विषये अत्र तात्पर्यं वर्तते। गौणश्चेत् न आत्मशब्दात् तदेव अत्र लिखितं वर्तते। आत्मशब्दः श्रूयते अत्र कुत्र? भाष्ये उक्तम् वाच्यत्वेन दृष्टः असौ सत्त्वोपादिकः न भवेत्। एवञ्च अत्र वाच्यत्वेन दृष्टः असौ सत्त्वोपादिकः अर्थात् सगुणब्रह्म इति न वक्तव्यम्। कुतः? आत्मशब्दात्। यस्मिन् शब्दवाच्यत्वम् उक्तं वर्तते तस्मिन्नेव पुरुषे आत्मशब्दप्रयोगः कृतः। आत्मैव इदमग्र आसीत् पुरुषविदः इति वाजसनेयके आत्मा वा इदमग्र एक एव आसीत् नान्यत् किञ्चनं मिषत् स ईक्षत लोकान्नुसृज इत्यैतरेयके च सृष्टेः पूर्वस्य पुरुषस्य आत्मशब्देन अभिधानात् तस्य शब्दस्य पूर्णे ब्रह्मणि मुख्यवृत्तता प्रागभानि वदन्ति तं तत्त्वविदास्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते। शुद्धे महाविभूताख्ये परे ब्रह्मणि शब्दते मैत्रेय भगवत्शब्दः सर्वकारणकारणे इत्यादि स्मृत्या च पूर्णस्य शुद्धस्य वाच्यत्वम् उररीक्रियते। न हि अवाच्यः शब्दितुं शक्यः। अवाच्यत्वं नाङ्गीकरणीयम्। सर्वशब्द अवाच्यस्य लक्षणायुक्तेः इत्यपि युक्तिः उत्तरत्र प्रदर्श्यते। हरे नमः। श्रीकृष्णार्पणमस्तु।